जय श्री राम। श्री हनुमते नमः। रावणान्तःपुरे प्रतिगृह्यं सीताया अन्वेषणं कुर्वतो हनुमतस्तां दृष्ट्वा दुःखम्। ततः स मध्यं गतमंशुमन्तं ज्योत्स्नावितानं मुहुरुद्वमन्तं ददर्श धीमान् भुवि भानुमन्तं गोष्ठे वृषं मत्तमिव भ्रमन्तं लोकस्य पापानि विनाशयन्तं महोदधिं चापि समेधयन्तं भूतानि सर्वाणि विराजयन्तं ददर्श शीतांशुमथाभियान्तम्। या भाति लक्ष्मीर्भुवि मन्दरस्था यथा प्रदोषेषु च सागरस्था तथैव तोयेषु च पुष्करस्था रराजसा चारुनिशाकरस्था। हंसो यथा राजतपञ्जरस्थः सिंहो यथा मन्दरकन्दरस्थः वीरो यथा गर्वितपुञ्जरस्थश्चन्द्रोऽपि बभ्राज तथाम्बरस्थः। स्थितः ककुद्मानिव तीक्ष्णशृङ्गो महाचलः श्वेत इवोर्ध्वशृङ्गः हस्तीव जाम्बूनदबद्धशृङ्गो विभाति चन्द्रः परिपूर्णशृङ्गः। विनष्टशीताम्बुतुषारपङ्को महाग्रग्राह विनष्टपङ्कः प्रकाशलक्ष्म्याश्रय निर्मलाङ्को रराजचन्द्रो भगवान् शशाङ्कः। शिलातलं प्राप्य यथा मृगेन्द्रो महारणं प्राप्य यथा गजेन्द्रः राज्यं समासाद्य यथा नरेन्द्रस्तथा प्रकाशो वीरराजचन्द्रः। प्रकाशचन्द्रोदयनष्टदोषः प्रविद्धरक्षः पिशिताशदोषः रामाभिरामेरितचित्तदोषः स्वर्गप्रकाशो भगवान् प्रदोषः। तन्त्रीश्वराः कर्णसुखाः प्रवृत्ताः स्वपन्ति नार्यः पतिभिः सुवृत्ताः नक्तञ्चराश्चापि तथा प्रवृत्ता विहर्तुमत्यद्भुतरौद्रवृत्ताः। मत्तप्रमत्तानि समाकुलानि रथाश्वभद्रासनसङ्कुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमांस कपिः कुलानि। परस्परं चाधिकमाक्षिपन्ति भुजांशपीनानधिविक्षिपन्ति परस्परं चाधिकमा